सर्पारिसेवितो देवः शरणम्। विदेहराज्ये कोदण्डगिरिग्रामे कोदण्डश्रेष्ठी नामकः कश्चन वणिक् निवसति स्म। सः प्रामाणिकतया वाणिज्यं करोति स्म। अतः जनाः सर्वे तम् आदरेण पश्यन्ति स्म। अरुणा तस्य एकमात्रा पुत्री। सा सुन्दरी विनयशीला च। दूरबन्धोः पुत्राय विनयाय पुत्री दातव्या, जामाता च पुत्रत्वेन गृहे स्थापनीयः इति कोदण्डश्रेष्ठिनः इच्छा। अतः सः विनयस्य पित्रे विवाहप्रस्ताववार्तां प्रेषितवान्। विनयस्य मात्रे एषः प्रस्तावः अरोचत। सा पतिम् उक्तवती, एतस्मिन् वर्षे वाणिज्ये अस्माकं महती हानिः जाता अस्ति। वयं महती ऋणगर्ते पतिताः। अतः एव कुन्तलद्वीपं प्रति वाणिज्यार्थं पुत्रं प्रेषयन्तः स्मः। किन्तु कोदण्डश्रेष्ठी प्रायः एतत् सर्वं न जानाति इति मन्ये इति। यद्यपि कुन्तालद्वीपस्य राज्ञः अनुज्ञा प्राप्ता अस्ति, विनयः अपि तत्र गमनार्थं सर्वविधसन्नाहं कृतवान् अपि अस्ति। तथापि मम तु भाति यत् कुन्तलदेशं प्रति विनयस्य गमनम् अपाकृत्य कोदण्डश्रेष्ठिनः पुत्र्याः वधूत्वेन स्वीकारः एव वरम् इति। तदा वरदक्षिणारूपेण प्राप्तेन धनेन ऋणं प्रत्यर्पयितुं शक्येत। वाणिज्यात् यत् प्राप्यते तेन सुखजीवनं कर्तुं शक्यम्। दूरदेशं प्रति विनयस्य प्रेषणात् अस्माकं या चिन्ता भवेत् सा अपि न स्यात्। यदि भवदानुग्रहः स्यात् तर्हि विदेशगमनं विनैव अत्रैव अस्माकं वाणिज्यं प्रगतिम् आप्नुयात् अपि इति उक्तवान् विनयस्य पिता। एतत् सर्वं शृण्वन् तत्रैव स्थितः विनयः तदा उक्तवान्, अम्ब, आर्थिकक्लेशं मनसि निधाय ईश्वरं चिन्तनं यत् क्रियते किं तत् उचितम्? क्लेशाः न खेदाय, किन्तु क्लेशात् भीतिः एव खेदाय। अस्माकं कुटुम्बस्य कष्टस्थितिः अन्यैः न ज्ञायेत इति मम अपेक्षा। तत्रापि वधूपक्षीयाः अस्मद्गृहस्य स्थितिं जानीयुः एव। तदा ते किं चिन्तयेयुः? ऋणप्रत्यर्पणार्थम् एव एषः विवाहः सम्पादितः इति ते वदेयुः। अस्मान् च अनादारेण पश्येयुः। अनन्तरं मया कदाचित् तेषां गृहे सेवकत्वेन स्थातव्यं भवेत्। अहम् अरुणां न इच्छामि इति एतस्य तात्पर्यं न। मम तु कथनस्य अयम् आशयः यत् विवाहात् पूर्वम् अहम् अपि तद्गृहीयतुल्यतां प्राप्नुयाम् इति। कुन्तलराजतः तु मया अनुज्ञा प्राप्ता अस्ति एव। तत्र अस्मद्देशीयानि वस्तूनि द्विगुणितमूल्येन विक्रीतानि भवन्ति। तत्र सुवर्णस्य अल्पमूल्यता। वर्षद्वयं यावत् तत्र स्थित्वा धनं सम्पाद्य अहं सुवर्णं पर्याप्तमात्रेण आनेतुं शक्नोमि। तदा अस्माकं स्थानम् अपि गौरवान्वितं भविष्यति। अतः वर्षद्वयं प्रतीक्षा क्रियताम् इति मम प्रार्थना इति। पुत्रस्य वचनं श्रुत्वा सन्तुष्टः पिता पत्नीम् उक्तवान्, वाणिज्यम् अस्माकं परम्परगता वृत्तिः। विनयः अपि वाणिज्ये निपुणः अस्ति एव। तदनुगुणम् एव सः उक्तवान् अस्ति, दैन्यप्रदर्शनं ममापि प्रियं न इति। अनन्तरं पुत्रम् उद्दिश्य, वत्स, मम एका सूचना। कोदण्डश्रेष्ठिनः पुत्रीं भवान् न परिणयेत् चेदपि कुन्तलद्वीपं प्रति गमनात् पूर्वं कदाचित् वा कोदण्डश्रेष्ठिनः दर्शनप्राप्तिः वरं स्यात् इति। विनयः कोदण्डश्रेष्ठिनं द्रष्टुं गतवान्। विनयं दृष्ट्वा कोदण्डश्रेष्ठी नितरां सन्तुष्टः। कुन्तलद्वीपं प्रति विनयस्य गमनं ज्ञात्वा सः उक्तवान्, वत्स,
समुद्रमार्गेण द्वीपान्तरं गत्वा वाणिज्यकरणं श्रमसाध्यम् अपायबहुलं च कार्यम्। अतः जामातृत्वेन भवन्तं प्राप्तुम् इच्छन् अहम् अनुज्ञादाने कष्टम् अनुभवामि। तथापि उत्साहवन्तं भवन्तं निषेद्धुम् अपि न शक्नोमि। उत्साहवतः भवतः गमनस्य निषेधः पापाय भवेत्। भवच्छ्रेयोभिलाषिणा मया अनुज्ञा दातव्या एव, किन्तु भवन्तम् एव जामातृत्वेन प्राप्तुम् इच्छामि अहम्। अतः एतावत्तु वदामि यत् वर्षद्वयाभ्यन्तरे भवान् प्रत्यागमिष्यति चेत् अरुणा भवते एव दास्यते इति। एतत् श्रुत्वा विनयः चिन्तितवान्। विवाहः एव वरम् इति पिता यदा उक्तवान् तदा अहं निराकृतिं प्रदर्शितवान् आसम्। इदानीं कोदण्डश्रेष्ठी अपि तदेव वदन् अस्ति। अरुणायाः विवाहः लाभाय अपि। अतः प्रयाणविचारं परित्यज्य अरुणाम् ऊढ्वा अत्रैव स्थितं चेदपि विशेषहानिः न भवेत्। किन्तु एतादृशविषयेषु अरुणा किम् अभिप्रैति इत्येतदपि मुख्यम् एव। अतः एतद्विषये तस्याः अभिप्रायः प्रष्टव्यः, तदनन्तरं यथोचितं निर्णेतव्यम् इति। विनयः अरुणया मिलितवान्। अरुणायाः सौन्दर्यं स्वभावः च विनयाय अरोचत। सः अरुणां पृष्टवान्, भवत्याः दर्शनस्य अनन्तरं कुन्तलद्वीपं प्रति गमनस्य इच्छा क्षीयमाणा अस्ति। भवतीं परिणीय अत्रैव स्थातुमिच्छा। भवत्याः पिता अपि तथैव अभिप्रैति। भवती किं वा अभिप्रैति एतद्विषये इति। तदा अरुणा मन्दहासपूर्वकम् उक्तवती, कोदण्डगिरिः वाणिज्यदृष्ट्या लघुग्रामः। वाणिज्यप्रतिभायुतस्य भवतः वाणिज्यार्थम् एषः ग्रामः सर्वथा अल्पः। साहसी वणिक् नूतने क्षेत्रे वाणिज्यं विस्तारयेत्। भवान् समुद्रमार्गेण गत्वा वाणिज्यं कृत्वा प्रभूतं धनं सम्पादयेत् इति मम इच्छा। देशविदेशेषु भवतः नाम प्रसिद्धं भवेत्। भवान् कियत् धनं सम्पादितवान् इत्यत्र मम न आस्था। विदेशतः आगतस्य श्रेष्ठवणिजः पत्नी इति ख्यातिम् अहं प्राप्तुम् इच्छामि। वर्षद्वयाभ्यन्तरे भवान् समर्थः अनुभवी वणिक् सन् यदि प्रत्यागच्छेत् तर्हि मम आनन्दः सीमातीतः स्यात्। तत्र प्राप्तः अनुभवः अत्र धनस्य प्रसिद्धेः च सम्पादने सहायकः स्यात्। कुन्तलदेशस्य राज्ञः अनुज्ञा भवता प्राप्ता अस्ति एव। एषः अवसरः योग्यरीत्या उपयोक्तव्यः भवता। उज्ज्वलोदर्कस्य निमित्तं तात्कालिकतया सुखस्य परित्यागः बुद्धिमत्ताम् एव दर्शयति इति। एतत् श्रुत्वा विनयः उक्तवान्, इदानीं मया ज्ञातं यत् पुरुषस्य साफल्यस्य हेतुरूपेण काचित् महिला भवति इति किमर्थं वदन्ति इति। विनयः अरुणायाः अनुरागपूर्णं शुभाशंसनं प्राप्य मातापित्रोः आशीर्वादं च स्वीकृत्य कुन्तलद्वीपं प्रति प्रयाणं कृतवान्। कुन्तलद्वीपे विनयः वाणिज्ये विशेषसाफल्यं प्राप्तवान्। वर्षद्वयाभ्यन्तरे सः पर्याप्तमात्रेण धनं सम्पादितवान्। गृहं प्रति सः तदा तदा धनं प्रेषयति स्म। एतेन गृहस्य ऋणभारः पूर्णतः अपगतः। तदीयः पिता पुनरपि वाणिज्ये प्रवृत्तः जातः। विनयः कुन्तलद्वीपे मेधावी वणिक् इति ख्यातिं प्राप्तवान्। अत्रान्तरे काचित् अहितकरी घटना घटिता। केचन कुन्तलराजस्य उपरि आक्रमणं कृतवन्तः, किन्तु सौभाग्यवशात् राजा प्राणापायात् रक्षितः। अनन्तरकाले अन्वीक्षणात् ज्ञातं यत् एतस्य कृतस्य हेतुभूताः विदेहदेशे वसन्ति इति। अतः कुन्तलदेशराजः विदेहराजाय सन्देशं प्रेषितवान्। अन्वीक्षणात् ज्ञातम् अस्ति यत्
कुतन्त्रकारिणः भवद्देशे रहसि स्थिताः सन्ति इति। भवद्देशं वयं मित्रदेशं भावयामः। मित्रदेशीयराजेन भवता दोषिणः अन्विष्य बद्ध्वा अस्मभ्यं समर्पणीयाः। यदि एतत् न क्रियते तर्हि भावनीयं भवति यत् दोषिणां कृते भवता सोद्देशम् आश्रयः दत्तः अस्ति इति। तदा मैत्र्याः भङ्गः अपि भविष्यति इति। एतावत् सन्दिश्य सः सूचितवान् आसीत् यत् यथा योग्यम् अन्वीक्षणं यदि न कार्येत तर्हि वाणिज्यादिनिमित्तम् अस्मद्राज्ये भवद्देशीयाः ये इदानीं वसन्ति ते सर्वे प्राणापहरणदण्डेन दण्ड्यन्ते इति। एतं सन्देशं प्राप्य विदेहराजः नितरां दुःखितः। सः गुप्तचरान् आहूय आदिष्टवान्, एतस्य दोषारोपणस्य सत्यासत्यता परीक्षणीया भवद्भिः। यदि अपराधी अस्मद्देशे एव कुत्रचित् स्यात् तर्हि सः निग्रहणीयः। सः उच्चपदे स्थितः अपि स्यात् कदाचित्, तथापि निर्दाक्षिण्यं कारागारे सः स्थापनीयः इति। गुप्तचराः समग्रे देशे स्वकीयं जालं प्रसार्य विशेषावधानेन अन्वेषणम् आरब्धवन्तः। सन्देहास्पदजनेषु तैः विशेषदृष्टिः निहिता। कथमपि कोदण्डश्रेष्ठिनी अपि तेषां परीक्षादृष्टिः पतिता। कोदण्डश्रेष्ठिनः बन्धोः विवाहावसरे एकः पुरोहितः एकः कविश्च उपस्थितौ। तयोः वासार्थम् एकः प्रकोष्ठः कल्पितः श्रेष्ठिना। पुरोहितः प्रकोष्ठस्य भित्तेः आणौ स्वयुतकं स्थापितवान् आसीत्। तस्य स्वीकरणसमये कथमपि तत् छिन्नम्। एतत् दृष्ट्वा कविः उक्तवान्, अस्ति नास्ति शिरो नास्ति, बाहुरस्ति निरङ्गुलिः, नास्ति पादद्वयं यस्य तच्छिन्नं कष्टम् आगतम्। धरणात् तु तत् सजीवं भविष्यति। एतत् वदन् हसितवान्। तदा पुरोहितः लघुकोपेन उक्तवान्, अलं भवतः कवनेन सूच्या एतत् समीकरिष्यामि इति। तदा कवेः दृष्टिः समीपस्थायाः अरुणायाः उपरि पतिता। कविः ताम् आहूय अवदत्, मह्यं ताम् आनीय ददातु, या च एकनेत्रा अपि काकीना। तम् अपि आनयतु। यश्च वर्धते क्षीयते च, किन्तु न चन्द्रः न वा समुद्रः। एतौ उभौ स्तः चेत् पुरोहितस्य कार्यं सुकरं स्यात् इति। एतानि वचनानि कोदण्डश्रेष्ठी अपि श्रुतवान् आसीत्। सः असन्तोषेण उक्तवान्, कविवर्य, गूढवचनैः अस्मान् कष्टे मा पातयतु भवान्। इदानीं देशे सर्वत्र गूढचराः अटन्तः सन्ति। यदि ते गूढचराः एतानि विलक्षणवचनानि शृणुयुः तर्हि वयं कष्टे पतेम इति। कोदण्डश्रेष्ठिनः आतङ्कं दृष्ट्वा कविः हसन्, मया विलक्षणवचनं किमपि न उक्तम्। एकनेत्रा सूची, वर्धते क्षीयते चैव यः सः तन्तुः। आलङ्कारिकः प्रयोगः कवीनां सहजः। भवतः गृहे वयम् आवासं कृतवन्तः खलु, अतः तया एव शैल्या आशीर्वादं करोमि। सर्परिसेवितो देवः तनोतु तव मङ्गलम्। भवता अपराधिनाम् अन्वेषणे निरतानां गूढचराणां विषयः उक्तः। अपराधिनः अत्र क्वचित् स्युः इति गूढचराणां भ्रान्तिः। अपराधिनः तु अन्यत्र भवन्ति। तेषाम् अपि सर्पारिसेवितः देवः एव शरणम् इति उक्तवान्। गुप्तचराः श्रेष्ठिनः गृहपरिसरे आसन् एव। तैः चिन्तितम्, कविः अपराधिनाम् आश्रयस्थानं साङ्केतिकतया सूचयन् अस्ति। सर्पाणां शत्रुः गरुडः, तेन सेवितः विष्णुः। अतः गुरुडाचार्यादिनामभिः युक्तेन शिल्पिना निर्मिते विष्णुपर्याय नामके मन्दिरे कुत्रचित् अपराधिनः सन्ति इति।
अतः ते तादृशस्य मन्दिरस्य अन्वेषणे निरताः जाताः। एवम् अन्वेषणात् तैः गरुडाचार्यनामकेन शिल्पिना निर्मितं नारसिंहमन्दिरं प्राप्तं, यच्च जीर्णावस्थाम् आपन्नम् आसीत्। तत्र अपराधिनां वासः अपि तैः अधिगतः। राजा तान् सर्वान् बद्ध्वा कुन्तलद्वीपराजाय अर्पितवान्। एतस्य फलतः विनयः, अन्ये वणिजः च सकुशलं स्वदेशं प्रत्यागताः। सर्वे तृप्त्या निःश्वसितवन्तः। कोदण्डश्रेष्ठी अरुणाविनययोः विवाहं सवैभवं निर्वर्तितवान्। आशीर्वाददानार्थं तस्मिन् विवाहदिने राजा अपि उपस्थितः आसीत्। विवाहसमारम्भे एव राजा तं कविम् अपि सत्कृतवान्, यश्च साङ्केतिकतया सम्भाषणं कुर्वन् अपराधिनां वासस्थानं सूचयन् राजानं देशं च अपवादकलङ्कात् रक्षितवान् आसीत्। मम साफल्यस्य कारणम् अरुणा एव इति सर्वदा वदति स्म विनयः। ख्यातिमन्तं समर्थं वणिजं पतित्वेन प्राप्तवती अरुणा पतिं साभिमानं सेवते स्म। कथा समाप्ता।